ओम ओर्द्वार श्री अद्य प्रीत्यदम शुभेशोमन मुहुर्ते महाो आग्नया प्रवर्तम सेलयुगे प्रथम पदे शिवद्वीपे भारतववर्षे भरतखंडे मेरोर्दिण दिग्भागे श्रीशैलस आग्रेय प्रदेशे कृष्णा कावे मध्यदेशे सौर्णमुखी नदी उत्तर दिग्भागे वेंकटाचल दक्षिण दिग्भागे तिरुपति परम क्षेत्रे श्री गाय महालक्ष्मी स्वरूपिणी श्री गायत्री माता अलंकार श्री विश्वासनाम संवत्सरे दक्षिणाय शरद ऋतुवे आश्वेजमासे शुक्लपक्ष बृहस्पतिवासर चवती तिद शुभ नक्षत्र स्वाति शुभ नक्षत्र युक्तायां वैद्रुति योगे गरज करने शुभ करने एवंगन विषय निविष्टायां शुभ तिदौ श्रीमान गायत्री मात देवता अभिषेकेन तदपरी अलंकारणाध्येन तदपरी नैवेद्य दीपाराधन कर्म मध्ये पूजां च करिष्ये ओम श्री गायत्री माता देवताभ्यो नमः पादयोः पादं पादयोः पाद्यं समर्पयामि ॐ भूर्भुवस्वः तस्य पितुर्वरेण्यं वर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् श्री गायत्री श्रीगायत्रीमादेवताभ्यो नमः हस्तयोः अर्घ्यं समर्पयामि ॐ भूर्भुवस्वः तस्वितुर्वरेण्यं भर्गो देवस्य धीमहि यो न प्रचोदयात् श्री गायत्री मादा देवताभ्यो नमः मके आत्मनियम समर्पयामि ओम भूर्भुवस्वः तस्वितुर्वरेण्यं भर्गो देवस्य यो न प्रचोदयात् श्री गायत्री मादा देवताभ्यो नमः शुद्धोदक स्नानं समर्पयामि

यस्यां हिरण्यं इन्देयं गामश्वं पुरुषानहम् अश्वभूपां रजमध्याम् अस्तिनाथप्रभोदिनीं श्रियं देवीमुपः पये श्रीर्मा देविषताम् आं सोऽस्मितां हिरण्यप्राकारामात्रां तुलन्तीं तृप्तां दर्पयन्दीं पद्मे स्थितां पद्मवरुणां तामिहोपह्वये स्त्रियम् चंद्रम प्रभासाम जश शाश्वतंतीम प्रियम लोके देव दुष्ट मदाराम ताम पद्मिनीमीम शरण महम प्रभज्ये लक्ष्मीर्मे नक्षताम रुणे आदित्य वर्णे तपसो दिजातो वनस्पति वृक्षोद विल्वह तस्य बला तपसानु तंतु मायांत रायाक्ष पाह्या अलक्ष्मिह उपैतु माम देव सगक्येतिच मनिनासह तादुर भोतोत्मिराश्रेस्निंचेति मृद्धिम दधातुमे शुक्तिपासा मलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमुद्धिं च सर्वान् निर्मद मे गृहात् कन्दद्वारान् दुरादर्शान् नित्यपुष्टान् करीषिरीम् ईश्वरीगु सर्वभूतानां तामिहोपह्ये स्त्रियम् श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु मनस काममाकूतिम् पाचः पशूनागुमृभमन्नश्यं मयि श्रीः श्ररयतां यशः कर्दमेन प्रजाभूतमयि सम्भवकर्दम श्रियं भासय मेकुले मातरं पद्ममालिनी आवस्नृजन्तु स्निग्ध्याणि चिक्लितवस वसमे गृहे निज देवे मातरं श्रियं भासय मेकुले आर्धं पुष्कर पुष्करिणीं पुष्टिं पिङ्गलं पद्ममालिनीं चन्द्रं हिरण्मयीं लक्ष्मीं जातमेदो ममावह आर्द्रां यः करिणीं यष्टिं सुवर्णां क्षेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातमेदो महावह कम आवह जातवेदो लक्ष्मीमनवगामिनीम्

पद्मानने पद्मभूरु पद्माक्षि पद्मसम्भवे भजस्व पद्माक्षि येन सौख्यं लभाम्यहम् अश्वदायि च गोधायि धनदायि महाधने धनं मे जुषुतां देवीं सर्वकामाद्रिद्धये पुत्रपौत्रधनं धान्यम् अस्मश्वाजाभिगोरधम् भवजी माता आयुष्मान तम करो तुमान चंद्राभाम लक्ष्मी मीशाराम सूर्याभाम श्रीमीश्वरीम चंद्र सूर्या की सर्वाभाम श्री महालक्ष्मी रूपास में है धनम अग्नि धनम वायु धनम सूर्यो धनम वसु धनम इंद्रो ब्रह्मपदिल वरुणम धनम अस्मिते वैनते यसोमं पिबसोमं पिबतुवृप्रः सोमं धनस्य सोमि नो मह्यं ददातु सोमिनि न क्रोधो न समात्सर्यं न लोभो नाशुभा भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जते सदा वर्षं तु ते विभावरिदिवो अभ्रस्य विद्यतः क्रोहं तु सर्वबीजान्यवब्रह्मद्विशोजहि

गम्भीरकर्तनाभिस्तरणमितशुभ्रवस्त्रोत्तरीयां लक्ष्मीर्देव्यैर्गजेन्द्रैर्मनिगणकचितैर्स्नापिता हेमकुम्भैः हे। नित्यं सा पद्महस्ता मम वसुतगृहे सर्वमाङ्गल्ययुक्तां लक्ष्मी कुक्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनिताम्

सिद्धि लक्ष्मी मोक्ष लक्ष्मी जय लक्ष्मी सरस्वती सरस्वती श्री लक्ष्मी श्री लक्ष्मी प्रसन्ना मम सर्वदा प्रसन्ना मम सर्वदा वरां पुष्पाशामभेति मुद्राम करैर्बहम तेम कमलासनस्तां बालार्ककोटी प्रतिभां त्रिनेत्राम् भजेह मम भगवदईश्वरेम ಂಗಲ್ವೇ ಶಿ ಸರ್ವಾ ದಸಾಧಕ ಶರಣ್ಯೆ ಗೌರಿ ನಾರಾಯಣಿ ನಮೋಸ್ತದೆ ಸರ್ವಂಗಲ ಮಾಂಗಲ್ೇ ಶಿವೆ ಸರ್ವಾ ಗೌರಿ ನಾರಾಯಣಿ ನಮೋಸ್ತೇ सक्तुमति पुनं तो धीरा मनसा अत्रासकाय सी जानते भद्रैषा लक्ष्मीर्तावाची प्रणोजेवी सरस्वतीवाचेर्वाचनी वीनामित गौरी मीमा सलीलानी चक्ष चतुष्पी अष्टापी नवपदी बभूपदी सहस्राक्षरपरमें ॐ भोद्भुवत्स्वहतस्य विदुंवरेण्यं वर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भोद्भुवत्सुवस्य विदुंवरेण्यं वर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ श्री गायत्री देवताभ्यो नमः ॐ शं नो मित्रश्यं वरुणः भवत्पर्यमां शं नो इन्द्रो बृहस्पतिः शंजो विष्णुसुरुक्रमः नमस्ते वा यो त्वमेव प्रत्यक्षं ब्रह्मासे त्वमेवा प्रत्यक्षं ब्रह्मावादिशम् ऋदमवादिशं सत्यमवादिशं तन्मावित्तद्भक्तारमावीत् आविन् आविद्भक्ताहारम् ॐ श्रीगायत्रीदेवताभ्योम् नमः ॐ भोर्भुस्वहदत् भर्गो देवस्य धीमहि यो यो प्रचोदया ओ श्या श्यादि ओ सहना सहनौन सह करवावहै करवा वह तेजस्वी नदीतमस्तु ओम ओं श्याम दिश्या भोजं वदिष्ये भुवनं वदिष्ये विद्या विद्यावदिष्ये विनयं वदिष्ये कीर्तिं वदिष्ये ब्रह्मा वदिष्ये अहमिद उपस्तरण उपस्तरणं मे प्रजायै पशूनां भूयासं प्राणापानौ मृत्योर्मापातं माहाशिष्टं मधुजनिष्ये मधुवदिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुवदेवाचमुद्यासगम् शश्रूषेऽन्याः मा देवावन्तु शोभायै पितुरोनुमदन्तु ॐ श्री गायत्री देवतां नमः ॐ शां दिश्यां दिश्यां देही गन्धद्वारान् दुराधर्शां नित्यपुष्टान् गणेशनीम् ईश्वरेगं सर्वभूतानां तामिहोपः पये श्रियम् ओम श्री गायत्री देवताभ्यो नमः अरिद्रा तूर्णा अभिषेकं समर्पयामि ओम नमो नमो स्वधा स्वहितल वरय नंबर्गो या देवी सर्वभूतेषु संस्थितायै ॐ नमस्तस्यै नमस्तस्यै नमस्त्यस्ते नमो नमः ॐ भो भोद्भुवस्वातस्य ऋतुर्वरेण्यं वर्गो देवस्य धीमहि यो नमः प्रचोदयाहात् ॐ श्री गायत्री माता देवताभ्यों नमः हरिद्राचूर्णाभिषेकं समर्पयामि शांवी चंद्रमौनी रमला उमा पार्वती काली हईमवति शिवात्रियिनी कात्यायनी भैरवी नवयवनी शुभकरी साम्राज्य लक्ष्मी गायत्री साम्राज्य लक्ष्मी कदाचिद्रोहि हरदेवता भगवती राजेश्वरी श्रीराजराजेशरी रत्नकंगन दरी तेयूरहरा बली जाति चंपक वैजरी ग्रीमय वैराजिता नमिते नाम न विमृ सदा स्त्री कौता स्त्री लक्ष्मी महासरस्वत्ये नमः महाअकिना महाकालने नमः ओम श्री गायत्री देवताभ्यो नमः का २

శ్రీ మహ మహాకాళి మహాలక్ష్మి మహాసరస్వతిస్వరూపిణి శ్రీ శ్రీ దుర్గామాతస్వపిణి శ్రీ గాయత్రి మాతృభవ శ్రీ ಬೈಟ್ ಇಸ್ ದಣ್ಣೆಡ್ಕೊಟ ಗೋಯಿಂದ ಗೋಯಿಂದ ವರ್ಷದ 3 ವರ್ಷ ನೀಚೆಲ್ಲಾ ತಿರುದ ಕೂಡ ಮಿವಿಚಿ ಪನ್ನಿಚೆಲ್ಲಾ ಮಿಚಿ ದಾಂತೊಳೋನೆ ಓಂ ಲಕ್ಷ್ಮಿಯ ಪ್ರದಾನ ಸಮಯೇ ಸುಂದರೇ ಲಕ್ಷ್ಮಿದಾ ನವಿದ್ರುಮಾ ಭಾಮ್ ವಿದ್ಯಾ ಪ್ರದಾನ ಸಮಯೇ

लेसन कोंको कोंको बेंगना मां स्वामी हम ये फोन देले दे रे एक खाली बोला कोसी ली वो से ये बोल फोन देले दे तो चना ये राव ओके तो दादा तो फोन देले दे तो आवे चले वीडियो की साथ में मारता हूं मारता हूं 20 साल रहा हां यह मात्रा है पहला कदम है देते हैं अब इधर है